ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जायं मुदीरयेत्। श्रीप्रजापतिरुवाच नमः पराया वितथानुभूतये गुणत्रयाभासनिमित्तबन्धवे अदृष्टधाम्ने गुणतत्त्वबुद्धिभिर्निवृत्तमानाय ददे स्वयंभुवे। न यस्य सख्यं पुरुषो वैति सख्युः सखा वसन् संवसतः पुरेऽस्मिन् गुणो यथा गुणिनो व्यक्तदृष्टेस्तस्मै महेशाय नमस्करोमि। देहोऽसवोक्षा मनवो भूतमात्राम् आत्मानमन्यं च विदुः परं यत् सर्वं पुमान् वेद गुणांश्च तज्ञो न वेद सर्वज्ञमनन्तमीढे। यदोपरामो मनसो नाम रूप रूपस्य द्रष्टस्मृतिसम्प्रमोषात् य ईयते केवलया स्वसंस्थया हंसाय तस्मै शुचिसद्मने नमः। मनीषिणोऽन्तर्हृदि सन्निवेशितं स्वशक्तिभिर्नवभिश्च त्रिवृद्धिभिः वह्निं यथा दारुणि पाञ्चदश्यं मनीषया निष्कर्षन्ति गूढम्। स वै ममाशेषविशेषमाया निषेधनिर्वाणसुखानुभूतिः स सर्वनामात् स च विश्वरूप प्रसीदताम् अनिरुक्तात्मशक्तिः। यद्यन्निरुक्तं वचसा निरूपितं धियाक्षभिर्वा मनसोत यस्य मा भूत्स्वरूपं गुणरूपं हि तत्तत् स वै गुणापाय विसर्गलक्षणः। यस्मिन् यतो येन च यस्य यस्मै यद्यो यथा कुरुते कार्यते च परावरेषां परमं प्राक्प्रसिद्धं तद्ब्रह्म तद्धेतुरनन्यदेकम्। यच्छक्तयो वदतां वादिनां वै विवादसंवाद भुवो भवन्ति कुर्वन्ति चैषां मुहुरात्ममोहं तस्मै नमोऽनन्तगुणाय भूम्ने। अस्तीति नास्तीति च वस्तुनिष्ठयोरेकस्तयोर्भिन्नविरुद्धधर्मणो आवेक्षितं किञ्चन योगसाङ्ख्ययोः समं परं ह्यनुकूलं बृहत्तत्। योऽनुग्रहार्थं भजतां पादमूलम् अनामरूपो भगवाननन्तः नामानि रूपाणि च जन्मकर्मभिर्भेजे समह्यं परमः प्रसीदतु। यः प्राकृतैर्ज्ञानपथैर्जनानां यथाशयं देहगतो विभाति यथानिलः पार्थवमाश्रितो गुणं स ईश्वरो मे कुरुतां मनोरथम्।